इयम् आकाशवाणी। सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः सुरेश चंद शर्मा। आदौ मुख्य वार्ताः। प्रधानमंत्री नरेन्द्र मोदी अद्य नागर विकास मन्त्रालयेन अथ ग्रामीण विकास मन्त्रालयेन च सम्बद्धैः मन्त्रालयैः समं समायोजयिष्यमाणं उपवेशनं सम्बोधयिष्यति। उत्तरप्रदेशे विधानसभा निर्वाचनान्तर्गतं चतुर्थ चरणस्य मतदानं अद्य भविता। विदेशमंत्री डॉ सुब्रह्मण्यम जयशंकर इंडो पैसिफिक क्षेत्रस्य सुरक्षायां योगदानाय यूरोपीय संघस्य तत्सम्बद्ध प्रतिबद्धतायाश्च स्वागतं कृतवान्। अपि च राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 670 कोट्युत्तर एकाब्जमितानि कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। प्रियाः श्रोतारः, कोरोना महामारीं विरुध्य राष्ट्रं ऐक्यभावनया युध्यते। भवन्तोऽपि अस्माभिः सह सुरक्षायाः उपायत्रयस्य संकल्पं स्वीकृत्य सुरक्षिताः भवन्तु। मुखावरकं सन्धारयन्तु, सामाजिक दूरतां परिपालयन्तु, पाणिपादं च यथासमयं प्रक्षालयन्तु, औषधमपि समवधानतापि। अथ वार्ताः विस्तरेण। प्रधानमंत्री नरेन्द्र मोदी अद्य नागर विकास मन्त्रालयेन अथ ग्रामीण विकास मन्त्रालयेन च सम्बद्धैः मन्त्रालयैः समं समायोजयिष्यमाणं उपवेशनं सम्बोधयिष्यति। एषः कार्यक्रमः केन्द्रीय वित्त संकल्प प्रपत्रे समुद्घोषितेषु संकल्पेषु प्रभावित्वेन कार्यान्वयनाय चर्चामभिलक्ष्य समायोजयिष्यते। सममेव कार्यक्रमे एतस्मिन् लिविंग नो सिटिजन बिहाइंड इत्याख्यं शीर्षकं समेत्य नैकेषु प्रकरणेषु चर्चा भविष्यति। उपवेशने एतस्मिन् प्राशासनिक अधिकारिणां विभिन्नानां मन्त्रालयानां प्रतिनिधीनां संस्थानानां परामर्शदातृणां विशेषज्ञानां अन्येषां हितधारकाणां च सहभागित्वं कल्पयिष्यते। ग्रामीण विकास मन्त्रालयेन सम्बद्धेषु विभिन्नेषु क्षेत्रेषु पृथक् पृथक् सत्राणि समायोजयिष्यन्ते। उपवेशने एतस्मिन् अन्तराल माध्यमेन 6 सत्राणि विशेषज्ञैः सह चर्चायै विचारमन्थनाय च निर्धारितानि सन्ति। उत्तरप्रदेशे विधानसभा निर्वाचनान्तर्गतं चतुर्थ चरणस्य मतदानं अद्य भविता। मतदानं प्रातः 7 वादनतः साय 6 वादनपर्यन्तं भविष्यति। एतस्मिन् चरणे 9 जनपदानां 69 विधानसभाक्षेत्रेषु मतदानं भविता। एतेषु जनपदेषु पीलीभीत, लखीमपुरखीरी, सीतापुर, लखनऊ, हरदोई, उन्नाव, रायबरेली, फतेहपुर, बांदा जनपदाश्च सम्मिलिताः सन्ति। अस्माकं वार्ताहरः संसूचितवान् यत् एतस्मिन् चरणे 24,600 प्रत्याशिनः रणक्षेत्रे समुपस्थिताः सन्ति, यत्र प्रायशः 2 कोटितोप्यधिकाः मतदातारः स्वमतानुप्रयोगं विधास्यन्ति। निर्वाचनायोगेन मतदान सम्बद्धाः व्यापक व्यवस्थाः समनुष्ठिताः सन्ति। विदेशमंत्री डॉ सुब्रह्मण्यम जयशंकर इंडो पैसिफिक क्षेत्रस्य सुरक्षायां योगदानाय यूरोपीय संघस्य तत्सम्बद्ध प्रतिबद्धतायाश्च स्वागतं कृतवान्। डॉ जयशंकर गतदिने पेरिस नगरे इंडो पैसिफिक सम्बद्धे यूरोपीय संघस्य मंत्रिस्तरीये सम्मेलने स्वविचारान् प्रकटयन् प्रोक्तवान् यत् एतेन हिन्द प्रशांत क्षेत्रे महत् योगदानं प्राप्स्यते। अपि च राष्ट्रव्यापी सूच्यौषध प्रयोगाभियानान्तर्गतं देशे साम्प्रतं यावत् 670 कोट्युत्तर एकाब्जमितानि कोरोना प्रतिरोधी सूच्यौषधानि वितरितानि सन्ति। केन्द्रीय स्वास्थ्य मन्त्रालयेन विज्ञापितं यत् देशे गतदिने प्रायशः 30 लक्षाधिकाः जनाः कोरोना प्रतिरोधी सूच्यौषधानि समधिगतवन्तः। सममेव 93,00,000+1 कोटितोप्यधिकाः जनाः कोरोना सूच्यौषधस्य पूर्वावधान परकाणि सूच्यौषधानि प्राप्तवन्तः इति वार्ताः।